नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य सप्तमकथायाः विषये आलोचनां करिष्यामः। एतस्याः सप्तमकथायाः शीर्षकस्य नाम एवं भवति। श्मश्रुणि चिह्नं न भवतु। परहितानन्दः नाम्ना एकः साधुः आसीत्। स प्रतिदिनं गंगायां स्नातुम् अगच्छत्। मार्गे एकस्याः वेश्यायाः सदनमासीत्। सा वेश्या एकं श्वेतकुक्कुरं पालितवत्यासीत्। साधोः श्मश्रु श्वेतं तथा मुखमण्डलं तेजोवत् आसीत्। यदा साधु स्नानार्थं गच्छन् तदा वेश्या श्वेतकुक्कुरं स्वाङ्के संस्थाप्य अवोचत्, भोः साधो कथय तव श्मश्रु श्वेतवर्णम् अस्ति, अथवा मम कुक्कुरस्य वर्णसदृशं भवति। साधु वेश्यायाः वचनं श्रुत्वा किमप्यनुक्त्वा अगच्छत्। एकदा परहितानन्दः मरणासन्नावस्थायाम् आसीत्। सर्वे भक्ताः तस्य सेवामकुर्वन्। हठादेव साधुः भक्तान् आदिदेश। युष्मासु कोऽपि गत्वा तामेव वेश्यामाहूय आनयतु। अन्तिमसमये वेश्यां प्रति साधोः भक्तिविषयमाकर्ण्य सर्वे आश्चर्यचकिताः अभवन्। तथापि साधोः अन्तिमेच्छां पूरयिष्यामः इति उक्त्वा कश्चन भक्तः वेश्यामाहूय समायातवान्। वेश्यां विलोक्य साधुः अवदत्, सर्वदा यदेव पृष्टवत्यासीत् इदानीं तदेव पृच्छ इति। वेश्या एतत् श्रुत्वा लज्जिताभूत्। झटित्येव साधोः पादयोः पतित्वा क्षमामयाचत। साधुः अवोचत्, अये कन्ये त्वं मां दयां कृतवती। त्वत्कारणात् आजीवनं मम श्वेतश्मश्रूणि कदापि कालिमा नालगत् इति। एतत् श्रुत्वा साधुः परहितानन्दः वेश्यामवलोक्य सगौरवमुवाच, अये कन्ये इदानीमुत्तिष्ठ, अद्य अहं
वक्तुं प्रभवामि यत् मम श्मश्रु तव कुक्कुर मुखापेक्षया अधिकं श्वेतम् अस्ति। एतद्दुक्त्वा साधुः ओमित्युवाच। तथा ओमित्युच्चार्य प्राणान् तत्याज। वेश्यायाः जीवनस्य परिवर्तनमभूत्। जीवनस्य अवशिष्टकाले वेश्यावृत्तिं त्यक्त्वा स्वात्मानं परोपकारकर्मणि न्ययोजयत्। शिक्षा कदापि कस्यापि उपहासः नैव कर्तव्यः। अद्य एतावत्पर्यन्तम् अहं सप्तमकथायाः विषये अवोचम्। श्वः अष्टमकथायाः विषये आलोचनां वयं करिष्यामः। धन्यवादाः। नमो नमः।